सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। तत्त्वस्य आचरणम्। कश्चन महात्मा गीताम् अधिकृत्य प्रतिदिनं प्रवचनं करोति स्म। कश्चन सज्जनः प्रतिदिनं तत् प्रवचनं श्रोतुम् आगच्छति स्म नियततया। एवमेव बहूनि वर्षाणि गतानि। तस्य सज्जनस्य अनुपस्थितिः कदापि न जाता। अथ एकदा प्रवचनकाले सः सज्जनः न दृष्टः। एतस्मात् महात्मा आश्चर्यान्वितः अभवत्। विचारणात् ज्ञातं यत् तस्य सज्जनस्य तरुणः पुत्रः हठात् मरणं प्राप्तवान् इति। महान् विषादः अनुभूतः महात्मा। रात्रौ 10 महात्मा ग्रन्थपरिशीलने मग्नः आसीत्। तदवसरे कुटीरस्य द्वारं कश्चित् अताडयत्। महात्मा उत्थाय द्वारम् उद्घाटितवान्। द्वारस्य पुरतः उपस्थितः आसीत् सः सज्जनः। महात्मा किमपि अजानन् इव व्यवहरन् अवदत्, आर्य, अद्य प्रवचनश्रवणाय भवता न आगतम् इति मन्ये इति। आम् श्रीमन्, अद्य भवत्प्रवचनश्रवणसौभाग्यं न आसीत् मम। गृहं प्रति आगतस्य अतिथेः सम्प्रेषणव्यवस्थायां व्यग्रः आसम् अहम्, सज्जनः अवदत्। महदाश्चर्यम् अनुभवन् महात्मा पुनः पृष्टवान्, किं सः अतिथिः अतिप्रमुखः आसीत्? सः कः? किमर्थं तस्य गमनस्य अवरोधः न कृतः भवता? तदीयनिर्गमनस्य अवरोधाय प्रयासः तु मया कृतः एव। 25 वर्षेभ्यः तस्य प्रीतिपूर्णः सहवासः आसीत् मम। अतः सम्प्रेषणव्यवस्थानिर्वहणे कश्चन क्लेशः समभूत्। एतस्य श्रवणात् महात्मनः नेत्राभ्याम् अश्रूणि आगतानि। भावगद्गदः सन् सः तस्य सज्जनस्य हस्तौ स्वहस्ताभ्यां गृहीत्वा, महोदय, वास्तविकः महात्मा अस्ति भवानेव। तरुणे पुत्रे दिवङ्गते अपि न अश्रूणि भवन्नेत्राभ्याम्। पुत्रस्य अन्त्यक्रियां निर्वर्त्य भवान् वदति, अतिथिः प्रेषितः इति। दुःखकाले अनुद्विग्नता या भवता दर्श्यते सा तु अपूर्वा एव। प्रायः मया अपि एवं व्यवहर्तुं शक्यं स्यात् किम् इति अहं न जाने इति अवदत्। तदा सः सज्जनः पुनः अवदत्, वयं सर्वे इहलोकम् आगतः अतिथयः इति भवता एव बोधितं ननु? अत्र आगतेन सर्वेण अपि कदाचित् वा एतत् अतिथिगृहं त्यक्तव्यमेव। प्रारब्धकर्मानुगुणं भवन्ति सम्बन्धाः वियोगाः च। दुःखकाले अनुद्विग्नता भवेत् इति भवता असकृत् बोधितम् एव। तस्यैव आचरणाय मया प्रयासः कृतः। बोधनं सुकरम्, आचरणं दुष्करम्। मनोदार्ढ्यम् अवलम्ब्य भवता तत्त्वं यत् अनुष्ठितं ततः अहम् आश्चर्येण स्तब्धः अस्मि, नतमस्तकः अस्मि। ममापि गुरुः अस्ति भवान् इति अवदत् महात्मा।